ॐ उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवननेत्रं रत्नरज्जूपमेयं तिमिरकरिमृगेन्दं बोधकं पद्मनीनां सुरवरमभिवन्द्यं सुन्दरं विश्वदीपम् ॐ शिखायां भास्कराय नमः ललाटे सूर्याय नमः ॐ भ्रूमध्ये भानवे नमः कर्णयोः दिवाकराय नमः नासिकायां भानवे नमः नेत्रयोः सवित्रे नमः मुखे भास्कराय नमः ओष्टयोः पर्जन्याय नमः पादयोः प्रभाकराय नमः ॐ ्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्राः ॐ हंसां हंसीं हंसूं हंसैं हंसौं हंसः ॐ सच्चतेजोज्वलज्वालामालिने मणिकुम्भाय हुं फट् स्वाहा ॐ स्थितिरूपककारणाय पूर्वाद्दिग्भागे मां रक्षतु ॐ ब्रह्म तेजोज्ज्वलज्वालामालिनी मणिखुम्भाय हुं फट् स्वाहा ॐ तारकब्रह्मरूपाय परयन्त्र परतन्त्र परमन्त्र सर्वोपद्रवनाशनार्थं दक्षिणदिग्भागे मां रक्षतु ॐ विष्णुतेजोज्ज्वलज्वालामालिने मणिकुम्भाय हुं फट् स्वाहा ॐ प्रचण्डमार्ताण्ड उग्रतेजोरूपिणे मुकुरवर्णाय तेजोवर्णाय मम सर्वराजस्त्रीपुरुष वशीकरणार्थं पश्चिमदिग्भागे मां रक्षतु ॐ रुद्रतेजोज्ज्वलज्वालामालिने मणिकुम्भाय हुं फट् स्वाहा ॐ भवाय रुद्ररूपिणे उत्तरदिग्भागे सर्वमृर्त्योपशमनार्थम् मां रक्षतु ॐ अग्नितेजोज्ज्वलज्वालामालिने मणिकुम्भाय हुं फट् स्वाहा ॐ तिमिरतेजसे सर्वरोगनिवारणाय ऊर्ध्वदिग्भागे मां रक्षतु ॐ सर्वतेजोज्ज्वलज्वालामालिने मणिकुम्भाय हुं फट् स्वाहा ॐ नमस्कारप्रियाय श्रीसूर्यनारायणाय अधो दिग्भागे सर्वाभीष्टसिद्ध्यर्थ्यं मां रक्षतु मार्ताण्डाय नमः भानवे नमः हंसाय नमः सूर्याय नमः दिवाकराय नमः तपनाय नमः भास्कराय नमः मां रक्षतु मित्ररविसूर्यभानुखगपूषा हिरण्यगर्भमारित्यादित्य सवित्रर्कभास्करेभ्यो नमः शिरस्थाने मां रक्षतु सूर्यादिनवग्रहेभ्यो नमः ललाटस्थाने मां रक्षतु धराय नमः ध्रुवाय नमः सोमाय नमः अथर्वाय नमः अनिलाय नमः अनलाय नमः पृचूषाय नमः प्रतापाय नमः मूर्धिन्नस्थाने मां रक्षतु वीरभद्राय नमः गिरीशाय नमः सम्भवे नमः अजैकपदे नमः अहिर्बुध्ने नमः पिनाकिने नमः भुवनादीश्वराय नमः दिशान्तपतये नमः पशुपतये नमः स्थाणवे नमः भवाय नमः ललाटस्थाने मां रक्षतु धात्रे नमः अंशुमते नमः पूष्णे नमः पर्जन्याय नमः विष्णवे नमः नेत्रस्थाने मां रक्षतु अरुणाय नमः सूर्याय नमः इन्द्राय नमः रवये नमः सुवर्णरेतसे नमः यमाय नमः दिवाकराय नमः कर्णस्थाने मां रक्षतु असिताङ्गभैरवाय नमः रुरुभैरवाय नमः चण्डभैरवाय नमः क्रोधभैरवाय नमः उन्मत् भक्तभैरवाय नमः भीषणभैरवाय भी नमः कालभैरवाय भी नमः संहारभैरवाय नमः मुखस्थाने मां रक्षतु ब्राह्मण्ये नमः महेश्वर्यै नमः कौमार्ये नमः वैष्णव्यै नमः वराहे नमः इन्द्राण्यै नमः चामुण्डायै नमः कण्ठस्थाने मां रक्षतु इन्द्राय नमः अग्नये नमः यमाय नमः निरृतये नमः वरुणाय नमः वायवे नमः कुबेराय नमः ईशानाय नमः बाहुस्थाने मां रक्षतु मेषादिद्वादशराशिभ्यो नमः हृदयस्थाने मां रक्षतु वज्रायुधाय नमः शक्त्यायुधाय नमः दण्डायुधाय नमः खड्गायुधाय नमः वासायुधाय नमः अङ्कुशायुधाय नमः गदायुधाय नमः त्रिशूलायुधाय नमः पद्मायुधाय नमः चक्रायुधाय नमः कटिस्थाने मां रक्षतु मित्राय नमः दक्षिणहस्ते मां रक्षतु रवये नमः वामहस्ते मां रक्षतु सूर्याय नमः हृदये मां रक्षतु भानवे नमः मूर्तिस्नाने मां रक्षतु ॐ खगाय नमः दक्षिणपादे मां रक्षतु पूष्णवे नमः वामपादे मां रक्षतु हिरण्यगर्भाय नमः नाभिस्थाने मां रक्षतु मरीचये नमः कण्ठस्थाने मां रक्षतु आदित्याय नमः दक्षिणचक्षुषी मां रक्षतु सवित्रे नमः वामचक्षुषी मां रक्षतु भास्कराय नमः हस्ते मां रक्षतु अर्काय नमः कवचे मां रक्षतु ॐ भास्कराय विद्महे महाज्युतिकराय धीमहि तन्नो आदित्यप्रचोदयात्